त्रिषष्टितमः सर्गः। दुःखानुचिन्तनं। स राजपुत्रः प्रियया विहीनः शोकेन मोहेन च पीड्यमानः विषादयन् भ्रातरमार्तरूपो भूयो विषादं प्रविवेश तीव्रं स लक्ष्मणं शोकवशाभिपन्नं शोके निमग्नो विपुले तु रामः उवाच वाक्यं व्यसनानुरूपमुष्णं विनिश्वस्य रुदन् स शोकं न मद्विधो दुष्कृतकर्मकारी मन्ये द्वितीयोऽस्ति वसुन्धरायां शोकेन शोको हि परम्पराया मामेति भिन्दन् हृदयं मनश्च पूर्वं मया नूनमभीप्सितानि पापानि कर्माण्यसकृत्कृतानि तत्रायमद्यापतितो विपाको दुःखेन दुःखं यदहं विशामि राज्यप्रणाशः स्वजनैर्वियोगः पितुर्विनाशो जननीवियोगः सर्वाणि मे लक्ष्मण शोकवेगमापूरयन्ति प्रविचिन्तितानि सर्वं तु दुःखं मम लक्ष्मणेदं शान्तं शरीरे वनमेत्यशून्यम् सीतावियोगात् पुनरप्युदीर्णं काष्ठैरिवाग्निः सहसा प्रदीप्तः सा नूनमार्या मम राक्षसेन बलाद्धृता खं समुपेत्य भीरुः अपस्वरं सस्वर विप्रलापा भयेन विक्रन्दितवत्यभीक्ष्णं तौलोहितस्य प्रियदर्शनस्य सदोचिता वृत्तमचन्दनस्य वृत्तौ स्तनौ शोणितपङ्कदिग्धौ नूनं प्रियाया मम नाभिभातः तत् लक्ष्मण सुव्यक्त मृदुप्रलापं तस्यामुखं कुञ्चिता केशभारं रक्षोवशं नूनमुपागताया न भ्राजते राहुमुखे यथेन्द्रः तां हारपाशस्य सदोचिताया ग्रीवां प्रियाया मम सुव्रतायाः रक्षांसि नूनं परिपीतवन्ती विभिद्य शून्ये रुधिराशनानि मया विहीना विजने वने या रक्षोभिराहृत्य विकृष्यमाणा नूनं विनादं कुररीवदीना सा मुक्तवत्या यतकान्तनेत्रा अस्मिन्मया सार्धमुदारशीला शिलातले पूर्वमुपोपविष्टा कान्तस्मिता लक्ष्मणजातः सा त्वामाह सीता बहुवाक्यजातं गोदावरीयं सरितामरिष्ठा प्रिया प्रियाया मम नित्यकालम् अप्यत्र गच्छेदिति चिन्तयामि नैनाकिनी याति हि सा कदाचित् पद्मानना पद्मविशालनेत्रा पद्मानिवाने तोमभिप्रयाता तदप्ययुक्तं न हि सा कदाचित् मया विना गच्छति पङ्कजानि कामं त्विदं पुष्पितवृक्षषण्डं नानाविधैः पक्षिगणैरुपेतं वनं प्रयाता तु तदप्ययुक्तमेकाकिनी साति बिभेति भीरुः आदित्य भो लोककृताकृतज्ञ लोकस्य सत्या नृतकर्मसाक्षिन् मम प्रिया सा क्व गता हृता वा शंसस्व मे शोकवशस्य नित्यं लोकेषु सर्वेषु च नास्ति किञ्चित् यत्तेन नित्यं विदितं भवेतत् शंसस्व वायो कुलशालिनीं तां मृता वा पथि वर्तते वा इतीव तं शोकविधेयदेहं रामं विसंज्ञं विलपन्तमेवम् उवाच सौमित्रिरदीनसत्त्वो न्याय्ये स्थितः कालयुतं च वाक्यं शोकं विमुञ्चार्य धृतिं भजस्व सोत्साहता चास्तु विमार्गणो स्याः उत्साहवन्तो हि नरा न लोके सीदन्ति कर्मस्वति दुष्करेषु इतीव सौमित्रिमुदग्रपौरुषं ब्रुवन्तमार्तो रघुवंशवर्धनः न चिन्तयामास धृतिं विमुक्तवान् पुनश्च दुःखं महदभ्युपागमत् इत्यार्षे श्रीमद्रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अरण्यकाण्डे दुःखानुचिन्तनं नाम 63तमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।